श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम्। श्रीगुरुभ्यो नमः। श्रीनिगमान्तमहादेशिकवर्याणां स्तोत्रग्रन्थेषु दयाशतकम् इति अष्टोत्तरशतश्लोकसमन्वितोऽयं ग्रन्थः सुप्रसिद्धः। किं नाम स्तोत्रम् इत्युक्तौ गुणिनिष्ठगुणाभिधानं स्तोत्रम् इति उच्यते। लक्ष्यवस्तुनः गुणानां चेष्टानां वा सङ्कीर्तनं स्तोत्रेषु क्रियते, किन्तु कवितार्किकसिंहस्य गतिरत्र भिन्ना। दया करुणा अनुकंपा इत्यादि शब्दैरुच्यमानं वस्तु न गुणी अपि तु साक्षात् गुण एव। नायं स्त्री वा पुरुषो वा, किन्तु दया इति स्त्रीलिङ्गशब्दः। अतः तद्रूपगुणे स्त्रीत्वम् आपादयित्वा तामेव श्रीवेङ्कटाचलपतेः पत्नीमिव सम्भाव्य तस्याः स्वरूप स्वभाव प्रभावान् सङ्कलय्य विलक्षणतया स्तौति कविरत्र। उच्यते खलु अपारे काव्यसंसारे कविरेव प्रजापतिः इति। स्वरचनासंसारे कर्तुम् अकर्तुम् अन्यथा कर्तुं च प्रभवति कविः। अतः कवितार्किकसिंहबिरुदाङ्कितोऽयं कविः अचेतनां पादुकां वा अमूर्तां दयां वा विश्वेशपत्नीरूपेण कलयति इत्यत्र किमाश्चर्यम्। यद्यपि अस्य स्तोत्रग्रन्थस्य व्याख्या विविधैः पूर्वसूरिभिः बहुधा विस्तरेण कृता वर्तते, तथापि ग्रन्थस्य अष्टोत्तरशतश्लोकानां स्थूलतः कः अर्थः इति ज्ञातुम् एवञ्च देशिकवर्याणां कवितासागरजलप्रोक्षणमात्ररूपोऽयं क्षुद्रयत्नः क्रियते। ग्रन्थस्य अस्य सम्पूर्णाध्ययनरूपानुग्रहः अस्मासु भवतु इति दयादेवीमेव सम्प्रार्थ्य आरभामहे। अत्र अवधेयम् एषा च चर्चा श्रीदेशिकव्याख्यानमालान्तर्गततया श्रीमत्पौण्डरीकपुरस्वामिनाम् आश्रमतः प्रचुरित एतत् पुस्तकद्वयमाधारीकृत्य प्रवर्तते। ईश्वरस्य अत्यधिकप्रमाणेन करुणा कदा अपेक्षते? यदा वयं शत्रुभिः परिवेष्टिता भवेम, अनन्यशरणाः सन्तः भगवन्तं प्रार्थयामः, तदा करुणया भगवान् अस्मान् रक्षितुं सन्नद्धो भवति। कृतयुगे पृथ्वीतः अतिदूरे निवसन्तः अस्मात् भिन्नरूपाः राक्षसाः शत्रवः आसन्। द्वापरयुगे स्वस्य भ्रातरः ज्ञातिजना एव शत्रवः अभवन्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति भगवद्वचनमनुपालयन् परात्परः भूमौ श्रीराम श्रीकृष्णादिरूपेण अवातरदिति शृण्मः। अधुना कलियुगे तावत् कलिमहिम्ना स्वस्य मन एव आत्मनः शत्रुर्भवति। इदानीं तादृशशत्रुभ्यः अस्मान् रक्षितुम् ईश्वरः पृथिव्यां पुनः कलियुगप्रत्यक्षदैवं श्रीवेङ्कटेश्वररूपेण अवातरत्। अत एव स्वामिदेशिकः वेङ्कटाचलपतेः दयामेव स्तौति दयाशतके। दयागुणस्य वैशिष्ट्यविषये ईषद् विचारयामो। आदौ ज्ञानशक्तिबलैश्वर्य वीर्य तेजांसि इति षड्गुणाः। इमे गुणाः भगशब्देन उच्यमानाः। इमे गुणाः यस्मिन् सन्ति स भगवान् भवति। एतेषु प्रमुखेषु षड्गुणेषु न दयेति गुणः अन्तर्भवति। परात्परस्य इमे गुणाः यद्यपि तस्य क्षमताप्रदर्शने समर्थाः, तथापि दयागुणेन विना इमे निरर्थका एव। यतोहि अस्माकं रक्षणे
सर्वापेक्षया अग्रे सरति दयागुण एव। येन विना न रक्षणकर्मणि उपक्रमते स्वयं भगवान्। इदमेव तथ्यम् उपस्थापयन्ति आचार्याः दयाशतकस्य 15तमे श्लोके। तदग्रे पश्यामः। गुणेषु वस्तुतः मेधागुणाः आत्मगुणाः इति प्रकारद्वयमिति। कुशाग्रबुद्ध्या विषयग्रहणं, तथ्यनिरूपणं, काव्यरचनादि गुणाः मेधागुणाः इति उच्यन्ते। के नाम आत्मगुणास्तरी? अत्र गौतमगृह्यसूत्रं प्रमाणं तत्रोक्तं दया सर्वभूतेषु शान्तिः अनसूया शौचम् अनायासो मङ्गलम् अकार्पण्यम् अस्पृहा इति इमे गुणाः आत्मगुणः इति। अत्रापि सर्वादौ उक्तः गुणः दया एव। अतः प्रायः भगवद्गुणेषु आश्चर्येण स्तोतुम् अयमेव गुणः चितः कविना। अस्तु, अधुना दयाशब्दस्य विशेषतां जानीमः वयम्। कृपा दयानुकम्पा स्याद् अनुक्रोशः इत्यमरः। अर्थात् करुणा, कृपा, अनुकम्पा, अनुक्रोशादिशब्दाः दयापदस्यैव पर्यायवाचिनः, किन्तु एतेषां प्रयोगे अल्पभेदो वर्तते। यथा करुणा, अत्र ईषत् जुगुप्सामिश्रितोऽयं भावः। यथा भिक्षुकेभ्यो याचकेभ्यो यत्किञ्चित् दत्त्वा तान् प्रेषयामश्चेत् तत्र करुणाशब्दः सेत्स्यति। अनुकम्पा, अन्यस्य दुःखं दृष्ट्वा स्वयमपि दुःखभावम् अनुभवति कश्चित्। अर्थात् आङ्ग्लेन वक्तव्यं चेत् सिम्पति इति शब्देन कथ्यते अनुकम्पा। अनुक्रोशः, क्रोशो नाम आक्रन्दः। अनुक्रोशो नाम एकस्य क्रोशस्य अनन्तरं समानभावनानुभूतिः, अनुचरति, अनुपालयति इत्यादिवत्। बलहीनोऽपि कदाचित् एनां भावनाम् अनुभवति, किन्तु एतद् विलक्षणतया सर्वशक्तस्य कस्यचन दुःखितं जनं प्रति न केवलं समानभावनानुभूतिः अपि तु तद्दुःखनिवारणचेष्टामपि प्रेरयति यदि तदा सा भावना दयेति अभिधीयते। अत्र वर्तते दयापदस्य वैशिष्ट्यं, यद् भगवतः दया अस्मान् संसारदुःखात् भयात् त्रायते। करावलम्बस्तोत्रोक्तरीत्या संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थभडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम् इति प्रार्थना अस्माभिः श्रुता स्यात्। तत्प्रार्थना समनन्तरमेव भक्तं रक्षितुम् अनुधावति भगवान् दयामहिम्नैव। अयमेव दयाशब्दस्य विशेषः। अस्मिन् स्तोत्रग्रन्थे अष्टोत्तरशतसङ्ख्याकाः श्लोकाः दशकेषु पुटीकृताः। अग्रिमभागात् एकैकस्य श्लोकस्य चर्चा प्रवर्तते। निगमान्तमहादेशिकाय नमः। श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।